ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ अष्टमोऽध्यायः। मैत्रेय उवाच सत्सेवनीयो भदपूरुवंशो यल्लोकपालो भगवत्प्रधानः बभूव विदेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णं शोकं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्घर्षणं देवमकुण्ठसत्त्वं विवित्सवत्सत्त्वमस्य कुमारमुख्यमुनयोऽन्यपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्दं यं वासुदेवाभिधमाननन्दी प्रत्यग्दृष्टाक्षाम्बुजकोशमीशदुन्मीलयन्दं विबुधो यदायक स्वर्धुन्युर्दाद्रै स्वजडागकाल्पकै रूपस्पृश्यन्दच्चरणोपधानं पद्मं यदर्चन्द्य हि चाचकन्याः सम्प्रेमनाना बलिभिर्वरार्थाः मुहुर्गृणन्दो वजसानुरागस्खलत्पदे न्यास्य कृतानि तञ्जान किरीटसाहस्रमणिप्रवेक प्रद्योदितो दामफणासहस्रं प्रोक्तं किलैतद्भगवत्तनेम निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायन पारमहंस्य मुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवे निताय पराशरायाद बृहस्पतेश्च प्रोवाच मह्यं स दयालुरुक्तो मुनिः पुलस्तेन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीत् यन्निद्रयामीलितदृङ्मीलयत् अहीन्द्रतल्पे दिशायान एकः कृदक्षणस्वरात्मरतौ निरीहः सौन्दशरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोधीरिदया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिवृष्टदृष्टे अन्तर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सूक्ष्यांस्तदाभिद्यददाभिदेशात् सपद्मकोशसखधोऽसितैष्टत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं स एव विष्णुः प्राविविशत् सद्वगुणभासं तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां च चाम्बोरुककर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि बिवृत्तनेत्र चत्वारि लेभेनुदिशं मुखानि तस्माद्युगान्तश्वसनावकूर्ण जलोऽग्नि चक्रात् सलिलाद्विरूढम् उभाश्रितः कञ्जमुलोकतत्त्वं नानात्मधाभिददाति देवः क एष योऽसामवञ्च पुरुष्टाम् एतत् कुतो वाब्जमनन्यतप्स्तु अस्तित्कतस्तादिक किञ्चनैत अधिष्ठितं यत्र सदानुभाव्यं स इत्थमुद्वीक्ष्य तदब्जनाळ आण्डीभिरन्तर्जलमाभिवेश नावार्गादस्तदकरलालनाळ नाभिं विजिन्वंस्तदभिदञ्जदाजः तमस्य पारे विदुरात्मसर्गं विजिन्वदो भूत्सुमहास्त्रिनेमीः यो देहभाजां भयमीरयाणः परीक्षिणोत्यायुजरस्य हेतिः ततो निवृत्तो प्रतिलब्धकामः स्वधिष्णमासाद्य पुनः स देवः शनैर्जितश्वास निवृत्तचित्तो नृसिद्धदारुढसमाधियोगः कालेन सोजः पुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तन्तर्हृदयेव भवाद
अपश्यतापश्यदयन्न पूर्वं मृळानगौराय तशेषभोग अपर्यङ्ग एकं पुरुषं शयानं फणादपत्रायुधमूर्धरत्नं भ्युर्भिर्हदद्वान्दयुगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाब्ध्रेः सन्द्रा भ्रदीवेरुरुक्ममूर्ध्नः रक्तोदनारौ नशदिः सौममनस्य वनस्रजो वेणुभुजाङ्कृपाङ्क्रेः आयामदो वित्सरदस्वमान देयेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणाशुकानां कृतश्रियोपाश्रितवेषदेकं पुंसां स्वकामाय विविक्तमार्गै अभ्यर्चदां कामदुःखात् कृपद्मं प्रदर्शयन्तं कृपया न केन्दुम् अयूकभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्थितेन परस्फुरत्नकुण्डलमण्डितेन शोणायितेनादरबिम्बभासा प्रत्यर्हयन्तं सुनसेन शुभ्राम् कदम्बकिञ्जल्कपिशङ्गवाससां स्वलङ्कृतं मेघया निदम्बे हारेण चानन्ददरेण वत्स श्रीवत्सवक्षस्थलवल्लभेन परार्ध्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रशाकम् अव्यक्तमूलं भुवनां कृपेन्द्र महीन्द्रभोगैरधिभीतवल्शं चराचरौको भगवन्महीन्द्र महीन्द्रबन्धुं सलिलोपगूढं किरीटसाहस्रहरिण्यशृङ्ग आविर्भवत्कौस्तुभरत्नमगर्भं निभीतमाम्नाय मधुवरदश्रिया स्वकीर्तिमय्या वनमालया हरिं सूर्येन्दुवायज्ञममं कृमामहि परिकृतं प्रार्थनकिरैर्दुसादतं तर्क्यैव तसा तन्नाभिसरसरोज आत्मानभृङ्गश्वसनं वियच्च ददर्श देवो जगदो विधाता नादः परं लोकविसर्गसृष्टिः सकर्मबीजं रजसोपरक्तः प्रजासि सृक्षयन्निव देव दृष्ट्वा असौक्तदृक्स्वर्गाभिमुखस्तमीड्यम् अव्यक्तवर्त्मन्य विवेशितात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।